Sri Subramanya Bhujangam, Level 2, Stanza 25 to 28. अपस्मारकुष्ठक्षयार्षः प्रमेह अपस्मारकुष्ठक्षयार्षः प्रमेह ज्वरोन्मादगुल्मादिरोगामहान्तः ज्वरोन्मादगुल्मादिरोगामहान्तः पिशाचाश्च सर्वे भवत्पत्रभूतिं पिशाचाश्च सर्वे भवत्पत्रभूतिं विलोक्य क्षणात्तारकारे द्रवन्ते विलोक्य क्षणात्तारकारे द्रवन्ते अपस्मारकुष्ठक्षयार्षः प्रमेह ज्वरोन्मादगुल्मादिरोगामहान्तः पिशाचाश्च सर्वे भवत्पत्रभूतिं विलोक्य क्षणात्तारकारे द्रवन्ते अपस्मारकुष्ठक्षयार्षः प्रमेह ज्वरोन्मादगुल्मादिरोगामहान्तः पिशाचाश्च सर्वे भवत्पत्रभूतिं विलोक्य क्षणात्तारकारे द्रवन्ते दृशिस्कन्दमूर्तिः श्रुतौ स्कन्दकीर्तिः दृशिस्कन्दमूर्तिः श्रुतौ स्कन्दकीर्तिः मुखे मे पवित्रं सदा तच्चरित्रं मुखे मे पवित्रं सदा तच्चरित्रं करे तस्य कृत्यं वपुस्तस्य भृत्यं करे तस्य कृत्यं वपुस्तस्य भृत्यं गुहे सन्तु लीना ममाशेषभावाः गुहे सन्तु लीना ममाशेषभावाः दृशिस्कन्दमूर्तिः श्रुतौ स्कन्दकीर्तिः मुखे मे पवित्रं सदा तच्चरित्रं करे तस्य कृत्यं वपुस्तस्य भृत्यं गुहे सन्तु लीना ममाशेषभावाः दृशिस्कन्दमूर्तिः श्रुतौ स्कन्दकीर्तिः मुखे मे पवित्रं सदा तच्चरित्रं करे तस्य कृत्यं वपुस्तस्य भृत्यं गुहे सन्तु लीना ममाशेषभावाः मुनीनामुताहो नृणां भक्तिभाजां मुनीनामुताहो नृणां भक्तिभाजाम् अभीष्टप्रदाः सन्ति सर्वत्र देवाः अभीष्टप्रदाः सन्ति सर्वत्र देवाः नृणामन्त्यजानामपि स्वार्थदाने नृणामन्त्यजानामपि स्वार्थदाने गुहाद्देवमन्यं न जाने न जाने गुहाद्देवमन्यं न जाने न जाने मुनीनामुताहो नृणां भक्तिभाजाम् अभीष्टप्रदाः सन्ति सर्वत्र देवाः नृणामन्त्यजानामपि स्वार्थदाने गुहाद्देवमन्यं न जाने न जाने मुनीनामुताहो नृणां भक्तिभाजाम् अभीष्टप्रदाः सन्ति सर्वत्र देवाः नृणामन्त्यजानामपि स्वार्थदाने गुहाद्देवमन्यं न जाने न जाने कलत्रं सुता बन्धुवर्गः पशुर्वा कलत्रं सुता बन्धुवर्गः पशुर्वा नरो वाथ नारी गृहे ये मदीयाः नरो वाथ नारी गृहे ये मदीयाः यजन्तो नमन्तः स्तुवन्तो भवन्तं यजन्तो नमन्तः स्तुवन्तो भवन्तं स्मरन्तश्च ते सन्तु सर्वे कुमार स्मरन्तश्च ते सन्तु सर्वे कुमार कलत्रं सुता बन्धुवर्गः पशुर्वा नरो वाथ नारी गृहे ये मदीयाः यजन्तो नमन्तः स्तुवन्तो भवन्तं स्मरन्तश्च ते सन्तु सर्वे कुमारः
कलत्रं सुता बन्धुवर्गपशुर्वा नरो वाथ नारी गृहे ये मदीयाः यजन्तो नमन्तः स्त्रुवन्तो भवन्तं स्मरन्तश्च ते सन्तु सर्वे कुमारः।